प्रभावी श्री अत्यन्तप्रभावी श्रीनीलसरस्वतिस्तोत्रं श्रीगणेशाय नमः श्रीसरस्वत्यै नमः घोररूपे महारावे सर्वशत्रुभयङ्करि भक्तेभ्यो वरदे देवि त्राहिमां शरणागतम् ॐ सुरासुरार्चिते देवि सिद्धगन्धर्वसेविते जाड्यपापहरे देवि त्राहिमां शरणागतम् जटा समायुक्ते जटाजूटसमु लोलजिह्वातणी सौम्य क्रोध धरे सौम्यक्रोधधरे ूपे रूपे चंडरूपे नमोस्तुते त्राहि नमस्तुभ्यंह शरणागत जड़ानाम जड़ताम हन्ति भक्तानाम भक्तवत्सला मूढ़तां देवी त्राहि दीमा शरणागत वं हुं हुं कामये बलि होम प्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतं बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरे देवी त्राहि मां शरणागतं इन्द्रादिविलसद्वन्द्ववन्दिते करुणामयि तारे ताराधिनाथास्ये हिमां शरणागतम् अष्टम्यां च चतुर्दश्यां नवम्यां यः पठेन्नरः षण्मासहिसिद्धिमाप्नोति नात्रकार्या विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते पीडायां वापि सङ्ग्रामे जाड्ये दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत् इति नीलसरस्वतिस्तोत्रं सम्पूर्णम्